अहं केसरिणः क्षेत्रे वायुना जगद आयुषा जातः कमलपत्राक्ष हनुमान् नाम वानरः सूर्यपुत्रं च सुग्रीवं शक्रपुत्रं च वालिनं सर्ववानर राजानौ सर्ववानरयूथपाः उपतस्थो महावीर्या मम च आमित्रकर्षण सुग्रीवेना भवत्प्रीते अनिलस्य अग्निना यथा निकृतः स ततो भ्रात्रा कस्मिंश्चित् कारण अंतरे ऋष्यमुखे मया सार्धं सुग्रीवो न्यवसचेरम् अथ दाशरथे वीरो रामो नाम महाबलः विष्णु मानुषरूपेण चचार वसुधातलम् स पतिः प्रेम अन्वेच्छन् सह भार्यः सह अनुजः स धनु धन्विनां श्रेष्ठो दण्डकारण्यम् आश्रितः तस्य भार्या जनस्थान आच्छलेन अपहृता बलात् राक्षसेन्द्रेण बलिना रावणेन दुरात्मना सुवर्णरत्नचित्रेण मृगरूपेण रक्षसा वञ्चयित्वा नरव्याघ्रं मारीचेन तदा अनघ